मणिदीपेश्वरायै च विद्महे श्रीचक्रेश्वराय च धीमहि तन्नो देवी प्रचोदयात्। ओम श्री मणिदीपेश्वरायै च विद्महे श्रीचक्रेश्वराय च धीमहि तन्नो देवी प्रचोदयात्। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माणं पापात्मा पापसम्भवः। त्राहि मां कृपया देवी शरणागतवत्सल। अन्यदा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी परमेश्वरा। आत्मप्रदक्षिणं समर्पयामि।